स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिय सर्वविद्यास्वरूपां तां शारदां प्रणमाम्यहम्। नमः श्रीयतिराजाय सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आन शृण्वन्नोतिभिः सीदसादनं महागणपतये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधितमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ओम्। रिपीट लाइन बाय लाइन। अत पुरुषो ह वै नारायणो कामयत प्रजासृजेयेति। नारायणो कामयत प्रजासृजेयेति। अत पुरुषो ह वै नारायणो कामयत प्रजासृजेयेति। शोह वै नारायणो कामयत प्रजासृजेयेति। नारायणात् प्राणो जायते। नारायणात् प्राणो जायते। मनः सर्वेन्द्रियाणि च मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी। युर्ज्योतिरापः पृथिवी विश्वस्य धारिणी। खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी। नारायणात् ब्रह्मा जायते। नारायणात् ब्रह्मा जायते। नारायणाद् रुद्रो जायते। नारायणादिन्द्रो जायते। नारायणात् प्रजापतयः प्रजायन्ते। नारायणात् प्रजापतयः प्रजायन्ते। प्रजायन्ते प्रजायन्ते। नारायणात् प्रजापतयः प्रजायन्ते।
नारायणाद्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागंसि नारायणाद्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागंसि नारायणाद्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागंसि शादित्या रुद्रा वसवः सर्वाणि च वसवः सर्वाणि च छन्दागंसि वसवः सर्वाणि च छन्दागंसि नारायणादेव समुत्पद्यन्ते नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते नारायणे प्रलीयन्ते ॐ अथ नित्यो नारायणः अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः कालश्च नारायणः दिशश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगं सर्वं एवेदगं सर्वं नारायण एवेदगं सर्वं यद्भूतं यच्च भव्यं यद्भूतं यच्च भव्यं निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः नारायणः एको नारायणः निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः
निरञ्जनो निर्विकल्पो निराख्यात शुद्धो देव एको नारायण न द्वितीयोऽस्ति कश्चित् न द्वितीयोऽस्ति कश्चित् य एवं वेद य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्रे व्याहरेत् ओमित्यग्रे व्याहरेत् नम इति पश्चात् नम इति पश्चात् नारायणायेत्युपरिष्ठात् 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 ओमित्येकाक्षरम् ओमित्येकाक्षरम् नम इति द्वे अक्षरे नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि पञ्चाक्षराणि नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पद एतद्वै नारायणस्याष्टाक्षरं पदम् स्याष्टाक्षरं नारायणस्याष्टाक्षरं नारायणस्य एतद्वै नारायणस्याष्टाक्षरं पदम् स्याष्टाक्षरम् एतद्वै नारायणस्याष्टाक्षरं पदम् स्याष्टाक्षरं नारायणस्य नारायणस्य दीर्घं स्या पक्र नारायणस्य अष्टाक्षर एतद्वै नारायणस्याष्टाक्षरं पदम् एतद्वै नारायणस्याष्टाक्षरं पदम् नारायणस्याष्टाक्षरं पदम् यो ह वै नारायणस्याष्टाक्षरं पदमध्येति नारायणस्याष्टाक्षरं पदमध्येति पदमध्येति यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रुवः सर्वमायुरेति अनपब्रुवः सर्वमायुरेति अनपब्रुवः सर्वमायुरेति मायुरेति मायुरेति अनपब्रुवः सर्वमायुरेति विन्दते प्राजापत्यगं रायस्पोषङ्गौ विन्दते प्राजापत्यगं रायस्पोषङ्गौ पत्यम् प्राजापत्यगं रायस्पोषङ्गौ पत्यम्
रायस्पोषं गौपत्यम् विन्दते प्राजापत्यगं रायस्पोषं गौपत्यम् प्रा पैन उदात्त विन्दते प्राजापत्यगम् विन्दते प्राजापत्यगम् विन्दते प्राजापत्यगं रायस्पोषं गौपत्यम् रायस्पोषं गौपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति ततोऽमृतत्वमश्नुत इति श्नु उदात्त ततोऽमृतत्वमश्नुत इति ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति य एवं वेद य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् प्रणवस्वरूपम् प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार मकार इति अकार उकार मकार इति तानेकधा समभरत्तदे तदोमिति ता अबाउट ता उदात्त तानेकधा समभरत्तदे तदोमिति तदे तदोमिति तदोमिति तानेकधा समभरत्तदे तदोमिति तदे तदोमिति तानेकधा समभरत्तदे तदोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात् त्वामुच्यते योगी जन्म संसार यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात् मुच्यते योगी जन्म संसार बन्धनात् ओम नमो नारायणायेति मंत्रोपासकः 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 ओम नमो नारायणायेति मंत्रोपासकः वैकुंठभुवनलोकं गमिष्यति वैकुंठभुवनलोकं गमिष्यति तदिदं परं पुंडरीकं विज्ञानघनं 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 तदिदं परं पुंडरीकं विज्ञानघनं तस्मात् तदिदावन्मात्रं तस्मात् तदिदावन्मात्रं
ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्तमेकं नारायणम् सर्वभूतस्तमेकं नारायणम् कारणरूपमकार परब्रह्मो कारणरूपमकार परब्रह्मो एतदथर्वशिरो योधीते शिरो योधीते एतदथर्वशिरो योधीते प्रातरधीयानो दिवसकृतं पापं रात्रिकृतं पापं नाशयति रात्रिकृतं पापं नाशयति एतदथर्वशिरो योधीते प्रातरधीयानो रात्रिकृतं पापं नाशयति थर्वशिरो योधीते प्रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति दिवसकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति यानो दिवसकृतं पापं माध्यन्दिनमादित्याभिमुखो धीयान माध्यन्दिनमादित्याभिमुखो धीयान दिनमादित्याभिमुखो धिया पंचपातकोपपातकात् प्रमुच्यते पंचपातकोपपातकात् प्रमुच्यते पंचपातकोपपातकात् प्रमुच्यते पंचपातकोपपातकात् प्रमुच्यते कोपपातकात् प्रमुच्यते माध्यन्दिनमादित्याभिमुखो धीयान पंचपातकोपपातकात् प्रमुच्यते मादित्याभिमुखो धीयान पंचपातकोपपातकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति न सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति
नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् ओम शांति शांति शांतिः हरिः ओम श्रीरामकृष्णार्पणमस्तु श्रीगुरुभ्यो नमः।